अस्तु अहं परश्वः मेलिष्यामि। धन्यवादः। भवतः नाम किम्? मम नाम महेशः। किं शिक्षणं प्राप्तं भवता? स्नातकोत्तरपदवी प्राप्ता अस्ति। पाठनानुभव कोऽपि अस्ति? आम्, वर्षं यावत् चिन्मय विद्यालये पाठितवान्। एवं, तत्र किमर्थम् उद्योगं त्यक्तवान् भवान्? अहं श्रुतवान् यत् भवतां विद्यालये इतोपि उत्तमः अवसरः अस्ति इति, अतः अत्र आगन्तुम् इष्टवान्। किं भवान् शिक्षकप्रशिक्षणं प्राप्तवान्? आम्, वर्षद्वयात् पूर्वमेव प्राप्तवान्। कक्षायां पाठनावसरे छात्राः यदि भवतः पाठनं न शृण्वन्ति तर्हि किं करोति भवान्? इतोपि आकर्षकतया पाठयितुं प्रयत्नं करोमि, येन ते अवश्यं शृणुयुः। शोभनम्, अनेन उत्तरेण अतीव सन्तुष्टोऽस्मि। धन्यवादः। अन्येषु केषु विषयेषु भवतः आसक्तिः अस्ति? पठने लेखने च महती आसक्तिः मम। किं किं लिखति भवान्? पद्यं, लेखं, वार्तां चापि लेखितुं शक्नोमि। समीचीनम्। अवकाशदिने किं करोति भवान्? कदाचित् ग्रामं गच्छामि, अन्यथा अग्रिमपाठस्य सज्जतां करोमि। उत्तमम्, इदानीं गन्तुम् अर्हति भवान्। सप्ताहाभ्यन्तरे वयं पत्रं प्रेषयिष्यामः। धन्यवादः। स्वागतम्।